हरि ओम श्री गुरुभ्यो नमः। भगवद्गीता नवमोऽध्यायः श्लोक 5। न च मत्स्थानि भूतानि न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः भूतभृन्न च भूतस्थः ममात्मा भूतभावनः ममात्मा भूतभावनः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः ममात्मा भूतभावनः भूतभृन्न च भूतस्थः ममात्मा भूतभावनः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः ममात्मा भूतभावनः।